నా యూట్యూబ్ ఛానల్ చూస్తున్న మీ అందరికీ స్వాగతం సుస్వాగతం ఈరోజు ఈ వీడియోలో దక్షిణామూర్తి స్తోత్రాన్ని విన్నాం పఠిద్దాం ఓం నమ మూర్తయే నిర్మలాయ ప్రశాంతాయ ప్రశాంతయూర్త ఈ గురు మూర్తివేద యోమపద్యాప్తదేహాయ दक्षिणामूर्तये नमः श्रीकैलासनिवासाय बालसीतांशुमौलये मुनिभिः सेव्यमानाय दक्षिणामूर्तये नमः सर्वज्ञाय त्रिनेत्राय शङ्कराय कपटिने गङ्गाधराय शर्वाय दक्षिणामूर्तये नमः प्रविलम्बितरुक्मा वा जटामण्डलधारिणे मुक्ताय ज्ञोपवीताय दक्षिणामूर्तये नमः विन्यस्तासव्यकुल्पाय दक्षिणोरुपदेशके नासाग्रशस्तनेत्राय दक्षिणामूर्तये नमः निग्धकल्माशकर्षाय कारुण्यामृतसिन्धदे स्मृतिमात्रागनाशाय दक्षिणामूर्तये नमः कलशं चाक्षमालञ्च ज्ञानमुद्राञ्च पुस्तकं करे चतुर्भिर्दधते दक्षिणामूर्तये नमः चिद्गानाय महेशाय वडमूलनिवासिने सच्चिदानन्दरूपाय दक्षिणामूर्तये नमः गुरवे सर्वलोकानां विषजे पवरोगिणां निधये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः नमप्रणवार्ताय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः ईश्वरो गुरुरास्मेति मूर्तिवेदाविभागिने व्योमपर्याप्तदेहाय दक्षिणामूर्तये नमः श्रीकैलासनिवासाय बालसीतांशुमौलये मुनिभिः सेव्यमानाय दक्षिणामूर्तये नमः सर्वज्ञाय त्रिनेत्राय शङ्कराय कपर्तिने गङ्गाधराय शर्वाय दक्षिणामूर्तये नमः प्रविलम्बितरुक्मा वा जटामण्डलधारिणे मुक्ताय क्षोपवीताय दक्षिणामूर्तये नमः विन्यस्सासव्यकुल्पाय दक्षिणोरुपदेशके नासाग्रशस्तनेत्राय दक्षिणामूर्तये नमः निग्धकल्माषकर्षाय कारुण्यामृतसिन्धदे स्मृतिमात्रागनाशाय दक्षिणामूर्तये नमः कलशं चाक्षमालञ्च ज्ञानमुद्राञ्च पुस्तकं करे चतुर्भिर्दधते दक्षिणामूर्तये नमः चिद्गानाय महेशाय वडमूलनिवासिने सच्चिदानन्दरूपाय दक्षिणामूर्तये नमः गुरवे सर्वलोकानां विषजे पवरोगिणां निधये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः नमप्रणवार्ताय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः ईश्वरो गुरुराह्नेति मूर्तिवेदाविभागिने व्योमपर्याप्तदेहाय दक्षिणामूर्तये नमः श्रीकैलासनिवासाय बालसीतांशुमौलये मुनिभिः सेव्यमानाय दक्षिणामूर्तये नमः सर्वज्ञाय त्रिनेत्राय शङ्कराय कपर्तिने गङ्गाधराय शर्वाय दक्षिणामूर्तये नमः प्रविलम्बितरुक्मा वा जटामण्डलधारिणे मुक्ताय क्षणोपवीताय दक्षिणामूर्तये नमः विन्यस्सासव्यकुल्पाय दक्षिणोरुपदेशके नासाग्रशस्तनेत्राय दक्षिणामूर्तये नमः निग्धकल्माषकर्षाय कारुण्यामृतसिन्धदे स्मृतिमात्रागनाशाय दक्षिणामूर्तये नमः कलशं चाक्षमालं च ज्ञानमुद्राञ्च पुस्तकं करे चतुर्भिर्दधते दक्षिणामूर्तये नमः चिद्गानाय महेशाय वडमूलनिवासिने सच्चिदानन्दरूपाय दक्षिणामूर्तये नमः गुरवे सर्वलोकानां विषजे पवरोगिणाम् निधये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः नमप्रणवार्ताय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः ईश्वरो गुरुराह्नेति मूर्तिवेदाविभागिने व्योम पर्याप्तदेहाय दक्षिणामूर्तये नमः श्रीकैलासनिवासाय बालसीतांशुमौलये मुनिभिः सेव्यमानाय दक्षिणामूर्तये नमः सर्वज्ञाय त्रिनेत्राय शङ्कराय कपर्तिने गङ्गाधराय शर्वाय दक्षिणामूर्तये नमः प्रविलम्बितरुक्मा वा जटामण्डलधारिणे मुक्तायज्ञोपवीताय दक्षिणामूर्तये नमः विन्यस्सासव्यकुल्पाय दक्षिणोरुपदेशके नासाग्रशस्तनेत्राय दक्षिणामूर्तये नमः निग्धकल्माशकर्षाय कारुण्यामृतसिन्धरे स्मृतिमात्रागनाशाय दक्षिणामूर्तये नमः कलशं चाक्षमालं च ज्ञानमुद्राञ्च पुस्तकं करे चतुर्भिर्दधते दक्षिणामूर्तये नमः चिद्गानाय महेशाय वडमूलनिवासिने सच्चिदानन्दरूपाय दक्षिणामूर्तये नमः गुरवे सर्वलोकानां विषजे पवरोगिणां निदये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः नमप्रणवार्ताय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः ईश्वरो गुरुराह्नेति मूर्तिवेदाविभागिने व्योमपर्याप्तदेहाय दक्षिणामूर्तये नमः श्रीकैलासनिवासाय बालसीतांशुमौलये मुनिभिः सेव्यमानाय दक्षिणामूर्तये नमः सर्वज्ञाय त्रिनेत्राय शङ्कराय कपर्तिने गङ्गाधराय शर्वाय दक्षिणामूर्तये नमः प्रविलम्बितरुक्मा वा जटामण्डलधारिणे मुक्तायज्ञोपवीताय दक्षिणामूर्तये नमः विन्यस्सातव्यकुल्पाय दक्षिणोरुपदेशके नासाग्रशस्तनेत्राय दक्षिणामूर्तये नमः निग्धकल्माशकर्षाय कारुण्यामृतसिन्धरे स्मृतिमात्रागनाशाय दक्षिणामूर्तये नमः कलशं चाक्षमालं च पुस्तकं करे चतुर्भिर्दधते दक्षिणामूर्तये नमः चिद्गानाय महेशाय वडमूलनिवासिने सच्चिदानन्दरूपाय दक्षिणामूर्तये नमः गुरवे सर्वलोकानां विषजे पवरोगिणां निदये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः नमप्रणवार्ताय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः ईश्वरो गुरुरात्मेति मूर्तिवेदाविभागिने व्योमपर्याप्तदेहाय दक्षिणामूर्तये नमः श्रीकैलासनिवासाय बालसीतांशुमौलये मुनिभिः सेव्यमानाय दक्षिणामूर्तये नमः सर्वज्ञाय त्रिनेत्राय शङ्कराय कपर्तिने गङ्गाधराय शर्वाय दक्षिणामूर्तये नमः प्रविलम्बितरुक्मा वा जटामण्डलधारिणे मुक्ताय ज्ञोपवीताय दक्षिणामूर्तये नमः विन्यस्तासव्यकुल्पाय दक्षिणोरुपदेशके नासाग्रशस्तनेत्राय दक्षिणामूर्तये नमः निग्धकल्माशकर्षाय कारुण्यामृतसिन्धरे स्मृतिमात्रागनाशाय दक्षिणामूर्तये नमः कलशं चाक्षमालञ्च ज्ञानमुद्राञ्च पुस्तकं करे चतुर्भिर्दधते दक्षिणामूर्तये नमः चिद्गानाय महेशाय वडमूलनिवासिने सच्चिदानन्दरूपाय दक्षिणामूर्तये नमः गुरवे सर्वलोकानां विषजे पवरोगिणां निधये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः नमप्रणवार्ताय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः ईश्वरो गुरुरास्मेति मूर्तिवेदाविभागिने व्योमपर्याप्तदेहाय दक्षिणामूर्तये नमः श्रीकैलासनिवासाय बालसीतांशुमौलये मुनिभिः सेव्यमानाय दक्षिणामूर्तये नमः सर्वज्ञाय त्रिनेत्राय शङ्कराय कपर्तिने गङ्गाधराय शर्वाय दक्षिणामूर्तये नमः प्रविलम्बितरुक्मा वा जटामण्डलधारिणे मुक्ताय क्षोपवीताय दक्षिणामूर्तये नमः विन्यस्सासव्यकुल्पाय दक्षिणोरुपदेशके नासाग्रशस्तनेत्राय दक्षिणामूर्तये नमः निग्नकल्माशकर्षाय कारुण्यामृतसिन्धदे स्मृतिमात्रागनाशाय दक्षिणामूर्तये नमः कलशं चाक्षमालञ्च ज्ञानमुद्राञ्च पुस्तकं करे चतुर्भिर्दधते दक्षिणामूर्तये नमः चिद्गानाय महेशाय वडमूलनिवासिने सच्चिदानन्दरूपाय दक्षिणामूर्तये नमः गुरवे सर्वलोकानां विषजे पवरोगिणाम् निदये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः नमप्रणवार्ताय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः ईश्वरो गुरुराह्नेति मूर्तिवेदाविभागिने व्योमपर्याप्तदेहाय दक्षिणामूर्तये नमः श्रीकैलासनिवासाय बालसीतांशुमौलये मुनिभिः सेव्यमानाय दक्षिणामूर्तये नमः सर्वज्ञाय त्रिनेत्राय शङ्कराय कपर्तिने गङ्गाधराय शर्वाय दक्षिणामूर्तये नमः प्रविलम्बितरुक्मा वा जटामण्डलधारिणे मुक्ताय ज्ञोपवीताय दक्षिणामूर्तये नमः विन्यस्सासव्यकुल्पाय दक्षिणोरुपदेशके नासाग्रशस्तनेत्राय दक्षिणामूर्तये नमः निग्धकल्माषकर्षाय कारुण्यामृतसिन्धरे स्मृतिमात्रागनाशाय दक्षिणामूर्तये नमः कलशं चाक्षमालञ्च ज्ञानमुद्राञ्च पुस्तकं करे चतुर्भिर्दधते दक्षिणामूर्तये नमः चिद्गानाय महेशाय वडमूलनिवासिने सच्चिदानन्दरूपाय दक्षिणामूर्तये नमः गुरवे सर्वलोकानां विषजे पवरोगिणां निदये सर्वविद्यानां स्त्रीदक्षिणामुक्तये नमः